लिङ्गं हरेः पुलगभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताङ्गिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमकृपा प्रणिहितानि गतागतानि मालाद्युतर्मधुकरेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्तिकनिकपक्ष्मनेत्रम् बोध्ये भवेन्मम भुजङ्गशयाङ्गनाया बाह्वन्तरे मुरजितस्त्रितकौस्तुभेया आरावलीय हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुजारि ललितो रसिकैटभारे दाराधरे स्फुतटिया तटिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं प्रदं प्रथम खलु यत्प्रभावात् माङ्गल्यभाजि मधुमादिनि मन्मदेन मय्यापतेस्तदमन्दरमीक्षणादं मन्दालसञ्चमकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमजानदक्ष्यम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदर सहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि मया दयाद्रदुष्टा त्रिविष्टपदमं सुलभं लभन्ते दृष्टिप्रकृष्टधमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविस्तरायाः दद्यार्दयादुकमनोतमा द्रविलाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशो विषण्ये दुष्कर्म कर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुभावः दीर्घीवदेति गरुडध्वज सुन्दरीति शाकम्भरीति सुशिशेखर वल्लभेति सृष्टिस्थितिप्रणय केळि सुसंस्थितायै तस्मै नमस्ते भुवनेक गुरो तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्नै नमोऽस्तु रमणीय गुणान्नवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळिकनिभाननायै नमोऽस्तु दुग्धोदरिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सार्धायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णुररसिस्थितायै
नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षदायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननि भवानि सरोरुहाक्षि तद्वन्दनानि दुरितोहरणोज्वतानि मामेव मातरसिकं कलयस्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलाद्रसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्धस्तिभिः कनककुङ्कुममुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीम् अशेषलोकाधिनाथगृहिणीम् अमृतादिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम् अकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः सुवर्णीये स्तुरिचिरभूमिवर्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभाजिनः भवन्ति ते भुवि बुधभावितांशयाः सुवर्णधारा स्तोत्रं यशंकराचार्य निर्मितं त्रिसन्ध्यं यः पठेन्नित्यं सकुमेरं समो भवेत्।